भारतं पूर्वम् इदानीं च द्वारका अतीतकरिमद्योतिका द्वारका भारतस्य पौराणिकस्थलेषु अन्यतमा। एतत् गुजरातराज्ये अस्ति। एतत् नगरं स्वयं श्रीकृष्णः एव प्रतिष्ठापितवान् इति जनैः विश्वस्यते। द्वारावती इति एतस्याः अपरं नाम। एतस्याः प्राचीनं नाम कुशलस्थली इति आसीत्। आख्यानतः ज्ञायते यत् श्रीकृष्णस्य राजधान्याः निर्माणार्थं समुद्रराजः किञ्चित् अपसृतवान्। ततः कृष्णः पर्याप्तमात्रेण भूमिं प्राप्तवान् इति। श्रीकृष्णस्य अवसानस्य अनन्तरं समुद्रराजः आत्मना दत्तां भूमिं प्रतिस्वीकृतवान्। तत्कारणतः भूयान् भागः समुद्रे लीनः जातः। यः भागः स्वस्य न आसीत् स च भागः न स्पृष्टः समुद्रराजेन। वेदद्वारका नाम्ना अयं द्वीपप्रदेशः अद्यापि द्रष्टुं शक्यः। वेदद्वारकासमीपे उत्खनततः ज्ञातम् अस्ति यत् एतस्मिन् प्रदेशे पूर्वं सुसमृद्धम् एकं नगरम् आसीत् इति। इदानीं यत् द्वारकानगरम् अस्ति तत् तस्मिन् स्थले निर्मितं षष्ठं नगरम्। तन्नाम एतस्मिन् स्थले इतः पूर्वं विविधे कालखण्डे पञ्चवारं नगराणि निर्मितानि आसन्। पुराणानि अपि ज्ञापयन्ति यत् श्रीकृष्णतः पूर्वम् एव अत्र नगरं किञ्चन आसीत् इति। मोक्षदायिकासु नगरीषु अन्यतमा अस्ति द्वारका। अन्याच्च अयोध्या, मथुरा, उज्जयिनी, वाराणसी, काञ्चीपुरम्, हरिद्वारं चेति। श्रीकृष्णस्य प्रासादः रैवतकपर्वतस्य मूलभागे आसीत्। पर्वतयोः मध्यभागे वा। वेदद्वारका पर्वतसमूहे प्रसृता अस्ति। एतस्य भूयान् भागः गुल्मैः आवृतः। प्राचीनमूर्तीनां स्मारकाणां च अवशेषाः एतस्मिन् प्रदेशे तत्र तत्र उपलभ्यन्ते। एतस्मात् स्पष्टं यत् अत्र पूर्वं नगरम् आसीत् इति। शङ्कराचार्यः भारतस्य चतुर्षु पवित्रस्थानेषु चतुरः मठान् स्थापितवान्। दक्षिणे शृङ्गगिर्यां, पूर्वस्यां पुरीनगर्यां, पश्चिमायां द्वारकायाम्, उत्तरे बदर्यां च तेन मठाः स्थापिताः। तेन स्थापितः मठः द्वारकाधीशमन्दिरस्य निकटे एव अस्ति। एतस्मिन् मन्दिरे रमणीया कृष्णप्रतिमा अस्ति। गोमतीनदीतीरे स्थितम् एतत् मन्दिरं श्रीकृष्णवंशीयः वज्रनाभः निर्मापितवान्। इदानीं या संरचना अस्ति तां राजा जगतसिंहराठौरः निर्मापितवान्। एषा भव्या विशाला च संरचना। सहस्रशः भक्ताः प्रतिदिनम् एतत् मन्दिरं द्रष्टुम् आगच्छन्ति। इदानीं यत् मन्दिरस्थानम् अस्ति तत्र पूर्वं कृष्णस्य जीवितकाले राजास्थानभवनम् आसीत्। षट्चत्वारिंशत्यधिक पञ्चदशशततमे वर्षे मेवाडस्य राज्ञी मीराबाई एतस्यां प्रतिमायां विलीना जाता इति काचित् जनश्रुतिः श्रूयते। मन्दिरस्य दक्षिणभागे शान्तगम्भीरा गोमतीनदी प्रवहति। देवालयतः 56 सोपानानि अवतीर्णानि चेत् नदी प्राप्यते। अग्रे एषा गुप्तरूपेण गङ्ग्या सङ्गता भवति इति जनाः भावयन्ति। एतस्य मन्दिरस्य 2 किलोमीटर् दूरे श्रीकृष्णस्य पत्न्याः रुक्मिण्याः मन्दिरम् अस्ति। तत्रैव नागेश्वरमहादेवतीर्थं नाम एकं प्राचीनं शिवमन्दिरम् अपि अस्ति। ततः अनतिदूरे एकं सरोवरम् अस्ति। श्रीकृष्णस्य बाल्यः सुहृदः यदा वृन्दावनतः तं द्रष्टुं द्वारकाम् आगताः तदा एतस्य सरोवरस्य तीरे वसतिं कृतवन्तः आसन्। एवं द्वारकानगर्याम्
आकृष्णात् आमीराबाई बहूनां श्रेष्ठपुरुषाणां स्मरणानि निहितानि सन्ति। द्वारकानगरसमीपे कानिचन आधुनिकानि यन्त्रागाराणि अपि सन्ति। तत्परिसरे जनसम्मर्दादीनि अशान्तिचिह्नानि दृश्यन्ते। तदितरेषु प्रदेशेषु तु प्रशान्तः परिसरः। आधुनिकजीवनस्य सर्वेषु साधनेषु सत्सु अपि अत्रत्यः परिसरः अतीतस्य गरिमाणम् एव प्राधान्येन स्मारयति। आधुनिकद्वारकायाम् अनेकाः शैक्षणिक-सांस्कृतिकसंस्थाः सन्ति। ताः सर्वाः अपि श्रीकृष्णनाम्ना सम्बद्धाः एव प्रायः। द्वारकावासिनः अद्यापि साभिमानं वदन्ति यत् अस्मदीयनगर्यां श्रीकृष्णः स्वयं वसन् राज्यभारं निर्वहति स्म इति। तेषाम् अयम् अभिमानः अवास्तविकः न खलु?